अथ नवग्रहस्तोत्रम् अस्य श्रीनवग्रहस्तोत्रमन्त्रस्य वेदव्यासऋषिः अनुष्ट्छन्दः नवग्रहस्तोत्रजपे विनियोगः जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिम् तमोघ्रं सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् दधि शङ्खतुषाराभम् क्षीरोदार्णवसन्निभम् नमामिशिनं देवं शम्भोन्मुकुटभूषणम् धरणीगर्भसम्भूतम् विद्युत्तेजः समुद्भवम् कुमारं शक्तिहस्तं च मङ्गलम् प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामम् रूपेणाप्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतं न माविशिनः सुतम् देवानां च ऋषीणां च गुरुं काञ्चन सन्निभम् गुरुं चैव त्रिलोकस्य तं गुरुं प्रणमाम्यहम् हेमकुम्भं ृणालाभम् दैत्यानां परमं गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम्